ಈ ಧನುರ್ಮಾಸದಲ್ಲಿ ಶುಕ್ರವಾರದ ದಿನ ಲಕ್ಷ್ಮೀ ದೇವಿಯನ್ನು ಆರಾಧಿಸುವುದು ಅತ್ಯಂತ ಶುಭಕರ ಈ ದಿನ ಲಕ್ಷ್ಮೀ ಮಂತ್ರ ಜಪ ಮಾಡಿದರೆ ಮನೆಯಲ್ಲಿ ಐಶ್ವರ್ಯ ಸೌಭಾಗ್ಯ ಹಾಗೂ ಶಾಂತಿ ಹೆಚ್ಚುತ್ತದೆ ಹಾಗಾಗಿ ಇಂದು ದೇವಿಯನ್ನು ಹೆಚ್ಚು ಹೆಚ್ಚು ಆರಾಧನೆ ಪೂಜೆ ಮಾಡಿದರೆ ತಾಯಿಯ ಕೃಪೆ ಹಾಗೂ ಆಶೀರ್ವಾದ ಸಿಗುತ್ತದೆ ವಿಶೇಷವಾದ ದಿನವಾದ ಇಂದು ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿಯಾಗಿ ಕೇಳಿ ಹಾಗೆ ರೇಣುಕಪ್ಪ ಯೂಟ್ಯೂಬ್ ಚಾನಲ್ಗೆ ದಯವಿಟ್ಟು ಸಬ್ಸ್ಕ್ರೈಬ್ ಆಗಿ ತಾಯಿ ಲಕ್ಷ್ಮೀ ದೇವಿಯ ಆಶೀರ್ವಾದ ಪಡೆಯಿರಿ ನಮಸ್ತೆ ಸ್ತು ಮಹಾಲಕ್ಷ್ಮೀ ಕೃಪ ಪ್ರಸಾದಿ शुभप्रसादिनी धनं देहि शुभं देवि सर्वकामार्दसादिनी ॐ देवी मम दुःखं विनाशय सौभाग्यं करुणां देहि भक्तानाम् अनुकम्पि नमस्तेस्तु महालक्ष्मी तव कृपप्रसादिनी धनं देहि शुभं देहि सर्वकामार्थसादिनी ॐ श्रीमहालक्ष्मी देवी मम दुःखं विनाशय सौभाग्यं करुणां देहि भक्तनाम् अनुकम्पिनी नमस्ते महालक्ष्मी तव कृपप्रसादिनि धनं देहि शुभम् सर्वकामार्दसारिनि ॐ श्रीमहालक्ष्मीदेवि मम दुःखं विनाशय सौभाग्यं करुणां देहि भक्तानाम् अनुकम्पिनि नमस्तेऽस्तु महालक्ष्मी तव कृपप्रसादिनि धनं देहि शुभं देहि सर्वकामार्थसादिनि ॐ श्री महालक्ष्मी देवि मम महा दुःखं विनाशय सौभाग्यं करुणां देहि भक्तानाम् अङ्कं नमस्तेस्तु महालक्ष्मी तव कृपप्रसादिनि धनं देहि शुभं देहि सर्वकामार्तसारि ॐ श्री महालक्ष्मीदेवी मम दुःखं विनाशय सौभाग्यं करुणां देहि भक्ताना अनुकम्पे नमस्तेस्तु महालक्ष्मी तव कृपप्रसादि धनं देहि शुभं देहि सर्व ॐ महालक्ष्मी मम दुःखं विनाशय सौभाग्यं करुणां देहि भक्तानाम् अनुकम्पि नमस्तेस्तु महालक्ष्मी तव कृपप्रसादिनी धनं देहि शुभं देहि सर्वकामार्थसारिनी ॐ श्रीं महालक्ष्मी देवी मम दुःखं विनाशय सौभाग्यं करुणां देहि भक्तानाम् अनुकम्पि नमस्तेऽस्तु महालक्ष्मी तव कृपप्रसादिनि धनं देहि शुभं देहि सर्वकामार्थसारिनि नमस्तेऽस्तु महालक्ष्मी तव कृपप्रसारिणि धनं देहि शुभं देवि सर्वकामार्थसारिणि ॐ देवी देवि दुःखं विनाशय सौभाग्यं करुणां देहि भक्ता ते स्तु महालक्ष्मि तव कृपप्रसारिणि धनं देहि शुभं देहि सर्वकामान्तस्सारिणि ॐ श्री महालक्ष्मी देवी मम दुःखं विनाशय सौभाग्यं करुणां देहि भक्तानां नस्तेस्तु महालक्ष्मी तव कृपप्रसादिनि धनं देहि शुभं देहि सर्वकामार्थसादिनी ॐ श्री महालक्ष्मी देवी मम दुःखविनाशय सौभाग्यं करुणां देहि भक्ताना अनुकम्पि नमस्तेऽस्तु महालक्ष्मी तव कृपप्रसारी धनं देहि शुभं देहि सर्वकामार्थसादि ॐ श्रीमहालक्ष्मीदेवि मम दुःखं विनाशय सौभाग्यं करुणा धनं शुभं देहि सर्वकामार्थसादिनी ॐ श्री महालक्ष्मी देवि मम दुःखं विनाशय सौभाग्यं करुणां देहि भक्तानाम् अनुकम्पिनि नमस्ते महालक्ष्मी तव कृपप्रसादिनि धनं देहि शुभं देवि सर्वकामान्तसादिनी श्री महालक्ष्मी देवी मम दुःखं विनाशय सौभाग्यं करुणां देहि भक्तानाम् अनुकम्पे नमस्तेऽस्तु महालक्ष्मी तव कृपप्रसादिनी धनं देहि शुभं सर्वकामार्थसारि ॐ श्री महालक्ष्मी देवी मम दुःखं विनाशय सौभाग्यं करुणा भक्तानां नमस्तेस्तु महालक्ष्मी तव कृपप्रसादि मम दुःखं विनाशय सौभाग्यं करुणाम् देहि भक्तानाकम्पे नमस्ते स्तु महालक्ष्मी तव कृपप्रसादि मम दुःखं विनाशय सौभाग्यं करुणां देहि भक्ताना नमस्ते नमस्तेस्तु महालक्ष्मी तव कृपप्रसादिनि धनं देहि शुभं देहि सर्वकामान्तस्साधि ॐ श्रीमहालक्ष्मी देवी मम श्री दुःखं विनाशय सौभाग्यं करुणां देहि बद्धानाम् अङ्कम्पि नमस्तेस्तु महालक्ष्मी तव कृपप्रसारिणि धनं देहि शुभं देहि सर्वकामाप्रसारिणि ॐ श्रीमहालक्ष्मी देवी मम श्री दुःखविनाशय सौभाग्यं कर्वां देहि भक्तानाम् अनुकम्पिनि नमस्तेस्तु महालक्ष्मी तव कृपप्रसादिनि धनं देहि शुभं देहि सर्वकामार्दसादिनि ॐ श्री महालक्ष्मी देवी मम दुःखं विनाशय सौभा and i स्तेऽस्तु महालक्ष्मी तव कृपप्रसादिनि धनं देहि शुभं देहि सर्वकामार्थसादिनी ॐ नमस्तेस्तु महालक्ष्मी तव कृपप्रसादिनी धनं देहि शुभं देहि सर्वकामार्थसादिनी ॐ श्री महालक्ष्मी देवी मम दुःखं विनाशय सौभाग्यं करुणां देहि भक्तानाम् अनुकम्पिनी नमस्तेस्तु महालक्ष्मी तव कृपप्रसादिनि धनं देहि शुभं देहि सर्वकामार्थसादिनी ॐ श्री महालक्ष्मी देवी मम दुःखं विनाशय सौभाग्यं करुणां देहि भक्तानाम् अनुकम्पिनी नमस्तेस्तु महालक्ष्मी तव कृपप्रसादिनि नं देहि देहि सर्वकामार्थसारिनी ॐ श्री महालक्ष्मी देवी मम महा दुःखं विनाशय सौभाग्यं देहि भक्तानाम् अनुकम्पिनी नमस्तेस्तु महालक्ष्मी तव कृपप्रसादिनि धनं दिनी ॐ श्री महालक्ष्मी देवी मम महा दुःखं विनाशय सौभाग्यं करुणां देवि भक्तानाम् अनुकम्पिनि नमस्तेऽस्तु महालक्ष्मी तव प्रसादिनी, धनं देवि शुभं देवि सर्वका य सौभाग्यं करुणां देवी भक्तानाम् अनुकम्पिनी नमस्तेस्तु महालक्ष्मीपप्रसाद